जाता अजावया तंजन्यम् वाराहिकी प्रोक्षन् पुरुखम् जातमग्रता तेन देवा अयजन्त साध्य ऋषयश्च एजत्पुरुखम् दददुः कतिधा व्यकल्पयन्नामुखम् किमस्य किम् बाहु किमूरुपादा उचेते ब्राह्मणो शमुखमासीद्वाहु राजन्यः कृतः ऊरो तदस्य जतवैश्याः पदव्याम् गुंसूद्रो अजायत चन्द्रमा मनसो तच्चक्षोः सूर्यो अजायत श्रोत्राद्वायश्च प्राणश्च मुखादग्निरजायतो नाभ्य आसीदन्तरिक्षगुम् शेष्णोर्द्योः शमवर्तत पदव्याम्बो मृदिशाः श्रोत्रा तथा लोकान् अकल्पयन् जत्पुरुषेण हविका देवादज्ञमतन्वतो वसन्तो सासि दाज्यम् ग्रीक्मैदमः शरद्भिः सप्त्यास्य सन्पारिधाय स्त्रीः सप्तासमिधाः कृताः देवा यज्ञतन्तन्वान अवधन् पुरुखम् पशुम् जग्नेन जन्यमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्याते अनाकम् महिमानः सचन्द्र जतरा पूर्वे साध्याः सन्ति देवाः आदभ्यः संव्रतः प्रतवैरशाश्व विश्वकर्मणः शमवर्तताग्रे तस्य तुष्टा विदति रूपमेति तन्मत्तस्य देवतमा जानमग्निभिः